ॐ श्रौत्रार्हन्ति चणिर्मुनिर्महर्षिभिरहरतिवन्तोष्टुयमानोऽप्यगुणो विभुर्जयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र उणादिषु द्वितीयं पादं पठन्तः स्मः। अस्य पादस्य सप्तमः पाठः अस्माकं क्रमे गतपाठः सम्पन्नः। तत्र विगतपाठे आरब्धस्य नप्तृनेष्टृतुष्टृत्यादिकस्य सूत्रस्य अवशिष्टानि उदाहरणानि सर्वादौ अस्माभिः गते पाठे जायां माति जामाता, माता, पिता, दुहिता इत्यादीनि साधितानि। ततः परं तत्र सुन्यसे ऋन् इति सूत्रं पठितं। सुशब्दे उपपदे असधातोः ऋन् प्रत्ययः भवति। स्वसा इति रूपं तत्र साधितं। ततः यतेर्वृद्धिश्च इति सूत्रं पठितं। यतधातोः ऋन् प्रत्ययः भवति, धातोः उपधा वृद्धिश्च भवति इति अर्थः दृष्टः। ततः नञ्च नन्देः इति सूत्रं पठितं। नै उपपदे सति नन्दधातोः ऋन् प्रत्ययः भवति, धातोः अचः च वृद्धिर्भवति। ननन्दति ननान्दा, मतान्तरेण ननन्दा ननन्दा इत्यपि भवति, नाम इह वृद्धिः नानुवर्तते इति केचन कथयन्ति। ततः दिवे ऋः इति सूत्रं पठितं। तत्र दिवधातोः ऋ प्रत्ययः भवति। देवृ इति शब्दः सिद्धः भवति। देवादेवरौ देवरः इत्यादीनि रूपाणि तत्र दृष्टानि। स्वामिनः देवृदेवरौ इति मूलेव कोशवाक्यपुरस्सरम् उदाहृतम्। ततः नयतेर्डिच्च, नी धातोः ऋ प्रत्ययः भवति, तस्य डितोद्भावः च अतिदिश्यते। तत्र न नरौ नरः इत्यादीनि उदाहरणानि साधितानि। तदनन्तरं सव्ये स्थच्छन्दसि इति सूत्रं पठितं। सव्ये उपपदे सति स्था धातोः ऋ प्रत्ययः भवति, तस्य निदोद्भावः च भवति वेदविषये गम्यमाने। तत्र सव्येस्थ इत्यत्र नाम ऋप्रत्यये परतः सव्येस्थृ इति शब्दः यदा साधितः तदा तत्र अम्बाम्ब इत्यादि सूत्रे पठितेन स्थास्थिन् स्थॄणामुपसङ्ख्यानमित्यनेन वार्तिकेन षत्वं विहितम्। अतः सव्येष्ठा सारथिः, सव्येष्ठरौ सव्येष्ठरः इत्यादीनि अन्यानि अपि रूपाणि अत्र दृष्टानि। ततः अर्तिसृधृधम्यम्यश्यवितृभ्यो निः इति अनिप्रत्ययविधायकं सूत्रं पठितं। ऋसृधृधम् अंश अश अवतृ एतेभ्यः धातुभ्यः अनि इति प्रत्ययः भवति इति सूत्रस्य अर्थः। अष्टभ्यः अनिप्रत्ययः स्यात् इति मूले उक्तमेव। ततः अरणिः सरणिः धरणिः धमनिः अमनिः अशनिः अवनिः तरणिः बाहुलकात् रजनिः इत्यपि भवति इत्यादीनि उदाहरणानि साधितानि। तदनन्तरम् आङि शुषेः समश्छन्दसि इति सूत्रं पठितम्। आङि उपपदे सति सन्नन्तात् शुषधातोः अनिप्रत्ययः भवति वेदे। तत्र आशुषुक्षणिः इति उदाहरणं साधितम् अग्निर्वात अर्थे। तदनन्तरं कृषेरादेश्च
चः इति सूत्रं पठितं। तत्र कृषधातोः अनिप्रत्ययः भवति। धातोः तत्र ककारस्य स्थाने चकारादेशः च भवति। चर्षणिः नाम जनः इत्यर्थः। तदनन्तरम् अदेर्मुट् च इति सूत्रं पठितम्। अद धातोः अनिप्रत्ययः भवति। प्रत्ययस्य मुडागमः च भवति। अद्मिः अर्थात् अग्निः इति रूपं साधितम्। अद्मनिः अर्थात् अग्निः इति रूपं तत्र साधितम्। ततः वृत्तेश्च इति अग्रिमं सूत्रं पठितम्। तत्र अर्ति सृधृ इत्यादि सूत्रात् अनि इति प्रत्ययस्य अनुवर्त्य वृत्तधातोः अनिप्रत्ययः भवति इति सूत्रार्थः दृष्टः। वर्तनिः इति सूत्रं साधितम्। गोवर्धनमते तु अत्र मुडागमोऽपि भवति इति कृत्वा वर्तमनिः इत्यपि रूपं भवति इति कथयति गोवर्धनाचार्यः। अस्तु। ततः क्षिपेः किच्च इति सूत्रं पठितं। क्षिपधातोः अनिप्रत्ययः भवति, स च कित् भवति। क्षिपणिः आयुधम् इति रूपं साधितं। ततः अर्चि शुचि हुसृपि छादिच्छर्तिभ्य इसिः इति सूत्रम् अग्रिमं पठितम्। अर्च इत्यादयः धातवः ये अत्र सूत्रे पठिताः तेभ्यः इसि इति प्रत्ययः भवति। अर्चिः, ततः हविः, सर्पिः, छदिः इत्यादीनि उदाहरणानि तत्र दृष्टानि। इदन्ततापि अस्य प्रत्ययस्य केश्चित् स्वीक्रियते। तेषां मते तु अर्चिः, अर्ची, अर्चयः एवं रीत्या रूपाणि भवन्ति। अन्यथा नपुंसकलिङ्गे अर्चिः, हविः इत्यादीनि रूपाणि भवन्ति। सान्तम् एव यदि एतम् अव्ययं स्वीकुर्मः तर्हि। ततः बृंहेर्नलोपश्च इति सूत्रं पठितं। बृंह धातोः इसि प्रत्ययः भवति, नकारस्य च लोपः भवति। बर्हिः न कुशशुष्मणोः इति उदाहरणं दृष्टम्। एतावन्ति सूत्राणि गते पाठे पठितानि। गतपाठस्य अन्ते व्याख्यापङ्क्तयः इत्थमासन्। अर्चिरिति सान्तोऽयं ज्वालाभासोर्नपुंस्यर्चि अर्चिः इत्यमरः। इदन्तोऽप्ययमिति निन्तात् अर्चेः अच इरिति इप्रत्यये साधुरिति भावः। छादि इति णिन्तादिसि णिलोपे उपधाहरस्वमाः इस्मन्निति छर्दति सारेति छर्दतिश्चातिसारश्च शूलञ्च यस्य सन्ति इति विग्रहः। बृंहेर्नलोपश्च ब्रीहिवृद्धौ अस्मादिसिः नकारस्य लोपश्चेत्यर्थः। बर्हिरिति उपधागुणे रूपम् इति। एतावत् पर्यन्तं व्याख्याभागं वयं गते पाठे पठितवन्तः। अयम् अस्माकं क्रमे उणादिषु द्वितीयस्य पादस्य सप्तमः पाठः प्रवृत्तः अभूत्। अधुना तावत् उणादिषु द्वितीयस्य पादस्य अष्टमः पाठः अस्माकं क्रमे आरब्धो भवति। तत्र अग्रे सूत्रं पठनीयं वर्तते। मूले व्याख्यायां च सूत्रं दृश्यते। द्वितेरिसिन्नादेश्चजः इति। तत्र द्युतेः इति पञ्चम्यन्तं भवति। इसिन् इति प्रथमान्तं भवति। आदेः इति षष्ठ्यन्तं भवति। च इति अव्ययं, जः इति प्रथमान्तं भवति। एवं खलु। ततः सूत्रार्थः द्रष्टव्यः।
व्याख्याता कथयति द्युतदीप्तौ इति धातुः अस्ति खलु। अस्मात् इसिन् प्रत्ययः, कः प्रत्ययः? इसिन्। आदेर्दकारस्य जकारश्च इत्यर्थः। आदिः यः दकारः तस्य जकारादेशः भवति। किं रूपं? ज्योतिः। तर्हि द्युत् इसिन्, इसिनः इस् अवशिष्यते। द्युत् इस्, आदेः दकारस्य जकारादेशः। ज्युत् इस् लघुपदगुणः, पुगन्तलघुपदस्य चैतन्येन। ज्योत् इस् ज्योतिस् इति शब्दः सिद्धः भवति। ज्योतिः, ज्योतिषी, ज्योतींषि इत्यादीनि अत्र उदाहरणानि भवन्ति। अग्रिमं सूत्रं वसौ रुचेः संज्ञायाम्। सम्यक्। वसौ इति सप्तम्यन्तं भवति, रुचेः इति पञ्चम्यन्तं भवति, संज्ञायाम् इति सप्तम्यन्तं भवति। द्युते ऋसिन्नादेशश्च जः इत्यतः इसिन् इत्यनुवर्तते। व्याख्याता सूत्रार्थं कथयति वसु उपपदे रुचदीप्तौ इत्यस्मात् इसिन् प्रत्ययः स्यात् संज्ञायाम् इत्यर्थः। सम्यक्। तत्र वसुरोचिः यज्ञः, वसुरोचिरिति व्याख्याता अपि कथयति। वसु उपपदे सति रुच धातोः इसिन् कृतः, तर्हि वसुरुच् इस् लघुपदगुणः, लघुपदस्य च। वसुरोच इस्, वसुरोचिस् एवं खलु। तर्हि वसुरोचिः इति पदम् अत्र विभक्तिकार्ये कृते सिद्धं भवति। सुप्रत्ययः तस्य हल्ङ्यायेन लोपः भवति, सकारस्य रुत्वं रेफः विसर्गः। वसुरोचिः यज्ञः इति अर्थो भवति। ततः अग्रे भवति सूत्रं भुवः कित् इति। तत्र भुवः इति पञ्चम्यन्तं, कित् इति प्रथमान्तं, द्युते ऋसिन्नादेश्च जः इति सूत्रात् इसिन् इति अनुवर्तते। तत्र सूत्रार्थः भवति, व्याख्याता कथयति भूसत्तायाम् इत्यस्मात् इसिन् प्रत्ययः स च कित् भवति इत्यर्थः। कित्वान् औणः एवं खलु। भू इस् गुणः न भवति, परन्तु उमनादेशस्तु भवति। अतः भुव इस् भुविस्, अतः भुविः भुविषौ भुविषः इत्यादीनि रूपाणि अत्र अवगन्तव्यानि। समुद्रार्थे इदं भवति पुल्लिङ्गे प्रायः। नपुंसकलिङ्गे चेत् भुविः भुवीषि भुवींषि इति भवेत्, परन्तु पुल्लिङ्गः इति पुल्लिङ्गमिति चिन्तयामः इति भाति। अस्तु, कोशः द्रष्टव्यः। अग्रे कथयति सहो नाम अग्रे सूत्रमस्ति सहोधश्च, मूले व्याख्यायाञ्च। सहः इति पञ्चम्यन्तं, धः इति प्रथमान्तं, च इति अव्ययपदं, द्युते ऋसिन्नादिसूत्रात् इसिन् इति अनुवर्तते। व्याख्याता सूत्रार्थं कथयति शहमर्षणे इत्यस्मात् इसिन् प्रत्ययः। तत्र मम पुस्तके प्रत्ययः इति जातमस्ति, तत्र य शब्दः इतोपि योजनीयः विसर्गसहितः। अस्तु, इसिन् प्रत्ययः अन्त्यस्य धकारश्चेत्यर्थः। अन्ते यः वर्तते धातोः तस्य हकारस्य स्थाने धकारः भवति। सधिरनड्वान् इति नाम सः इसिन्, सः इस्, हकारस्य धकारः, सध् इस् सधिस्, सधिः सधिषौ सधिषः इत्यादीनि रूपाणि अत्र अवगन्तव्यानि। अनड्वान् नाम वृषभः इति अर्थः। सहते परिश्रम आयासम्, अतः सः सधिः। अग्रे सूत्रं भवति पिबते स्थुकु इति। सम्यक्। पिबतेः इति पञ्चम्यन्तं भवति, थुक् इति प्रथमान्तं भवति, द्युते ऋसिन् इत्यादि सूत्रात् इसिन् इत्यनुवर्तते। सूत्रार्थः भवति, व्याख्याता कथयति
पापाने अस्मात् इसिन् धातोश्च थुगागमः इत्यर्थः। सम्यक्। तर्हि पा इस् पाथ् इस् पाथिस् व्याख्याता कथयति पाथिः इति रूपं मूले उक्तं पाथिश्चक्षुस्समुद्रयोः। चक्षुषः अर्थे अपि अयं शब्दः प्रयुज्यते, पाथिस् इति समुद्रार्थे अपि प्रयुज्यते इति। अग्रे सूत्रं भवति जनेरुसिः इति। जनेः इति पञ्चम्यन्तम्, उसिः इति प्रथमान्तं। व्याख्याता सूत्रार्थं कथयति जनीप्रादुर्भावे अस्मात् उसि प्रत्ययः इत्यर्थः। एवं खलु। तर्हि जन् उस् जनुस् विभक्तिकार्ये कृते जनुः जनुः जनुषि जनूंषि इत्यादीनि रूपाणि भवन्ति। जनुर्जननम् इति उक्तं खलु मूले, जन्म जननम् इति अर्थः भवति। अग्रे सूत्रं भवति मनेर्घश्छन्दसि। मनेः इति तत्र पञ्चम्यन्तं भवति। मनेर्धः धः द्वितीयं पदं भवति, प्रथमान्तं छन्दसि इति सप्तम्यन्तम्। जनेरुसिः इत्यतः उसिः इत्यनुवर्तते। तत्र मनु व्याख्याता कथयति मनु अवबोधने अस्मात् उसि प्रत्ययः धातोः अन्तादेशश्च धकारः इत्यर्थः। लक्ष्यं भवति मधुः इति। तर्हि मन् उस् उसि इत्येतस्य उस् अवशिष्यते खलु। नकारस्य धकारः मध् उस् मधुस् खलु। मधु मधुः इति जायते। अयं सकारान्तः शब्दः वर्तते। उकारान्तः मधुः भिन्नः। मधुः नपुंसकलिङ्गे यदि तर्हि मधुः मधुषी मधूंषि। नपुंसकलिङ्गे चेत्, पुंलिङ्गे चेत् मधुः मधुषौ मधुषः। एवं खलु। अस्तु। अग्रे सूत्रं प्रति व्याख्याता इङ्गितं करोति अर्तिप्रुवपि। मूले पश्यामश्चेत् अर्तिप्रुवपि अति तनि धनि तपिभ्यो नित् इत्यस्ति। तत्र अर्तिप्रुवपि इत्यादि प्रथमं पदं पञ्चम्यन्तम् अस्ति, नित् इति प्रथमान्तं भवति। जनेरुसिः इत्यतः उसिः इत्यनुवर्तते। व्याख्याता सूत्रार्थ धात्वर्थनिर्देशपूर्वकं कथयति। तत्र सूत्रार्थं ऋगतौ प्रुरुपालनपूर्णयोः डुवप बीजसन्ताने यजदेवपूजनादौ तनुविस्तारे धनधान्ये तपसन्तापे एभ्यः उसि प्रत्ययः स्यात्। सप्तवर्तन्ते तस्य तदेव स च निद् भवति इत्यर्थः। नित्तं स्वरार्थं, नित्स्वरः यथा प्रवर्तेत नित्यादिर्नित्यमित्यादिभिः। सम्यक्। तत्र क्रमशः एकमेकं धातुमादाय उदाहरणानि पश्यामः। ऋगतौ अरुः इति रूपं दत्तं। तत्र ऋ उस् धातोः गुणः अर् उस् अरुस् अरुर्द्विषदन्तस्य इत्यत्रापि अस्माभिः अयं शब्दः श्रुतः आसीत् खलु, साधितः अत्र। सम्यक्। अरुः इति सिद्ध्यति। सूर्यः अथवा व्रणविशेषः इति अर्थः भवति अरु इत्येतस्य। पृधातोः उसि परुः, मूले कथयति ग्रन्थिः। वपधातोः उसि वपुः, वपुः वपुषि वपुंषि। यजधातोः मूले कथयति उसि यजुः, यजुः यजुषि, यजूंषि। तनधातोः
उसी तनुः तनुः तनुषी तनूंषि तदेव मूले साक्षात् कथयन्नपि अस्ति तनुः तनुषी तनूंषि एकः शब्दः स्त्रीलिङ्गे साधितः उकारान्तः सः भिन्नः धनधान्य इत्यतः उसी धनुः अस्त्रियां नाम पुल्लिङ्गे अपि भवति नपुंसकलिङ्गे अपि भवति कथयति अग्रे मूले धनुर्वंशविशुद्धोऽपि निर्गुणः किं करिष्यति सान्तस्य उदन्तस्य वा रूपं किं धनुः इति अस्मिन् काव्यवाक्ये ततः तपधातोः तपुः कोऽर्थः सूर्याग्निशत्रुषु सूर्याग्निशत्रुषु सूर्यः इति अर्थः भवति अग्निः इत्यपि भवति शत्रुः इत्यपि भवति इति इमानि उदाहरणानि अत्र भवन्ति अग्रे सूत्रं वर्तते एतेर्णिच्च एतेः इति पञ्चम्यन्तं भवति णित् इति प्रथमान्तं भवति च इति अव्ययपदं भवति इणधातोः ष्टिपानिर्देशः वर्तते एतेः जनेरुसिः इत्यतः उसिः इत्येन वर्तते व्याख्याता कथयति इणगतौ इत्यस्मात् उसि प्रत्ययः स च अणिद् भवति इत्यर्थः अणित्वात् वृद्धिः इति च कथयति तत्र रूपं साध्यते आयुः इति आयुः आयुषि आयुंषि इति भावः मूले रूपद्वयं दत्तमस्ति खलु तद् इ उस् उसः णित्वात् अचम्यणिति ऐ उस् आयादेशः आय उस् आयुः आयुषि द्विवचने बहुवचने आयुंषि इत्यादीनि रूपाणि भवन्ति अग्रे सूत्रं भवति क्षदेः षिच्च क्षदेः इति पञ्चम्यन्तं षित् इति प्रथमान्तं च इति अव्ययपदं भवति तत्र जनेरुसिः इत्यतः उसिः इत्येन वर्तते व्याख्याता कथयति क्षन्तव्यः क्षदेः इति नास्ति खलु चक्षेः षिच्च क्षन्तव्यः मया प्रमादः कृतः चक्षेः षिच्च इति चक्षेः इति पञ्चम्यन्तम् अस्तु व्याख्याता कथयति चक्षिं व्यक्तायां वाचि अस्मात् उसिः स च षिद् भवति इत्यर्थः षित् तु फलमाः तर्हि स्थितिः का जाता तावता चक्ष उस् मूले कथयति षित्वात् सार्वधातुकत्वेन ख्याय बाधः ख्यायादेशो न भवति इति भावः व्याख्याता कथयति सार्वधातुकत्वेनेति चक्षते रूपादिकम् अनुभवन्ति अनेन इति चक्षुः तर्हि प्रकृतकरणे प्रत्ययः भाति बहुलकात् इति चिन्तयामः चक्षुः चक्षुषी चक्षुंषि इत्यादीनि रूपाणि भवन्ति चक्षुस् इति मूलशब्दतः ततः अग्रे सूत्रं भवति मूले व्याख्यायां च मुहेः किच्च मुहेः पञ्चम्यन्तं कित् इति प्रथमान्तं च इति अव्ययं भवति मुहधातोः उसि इति प्रत्ययः भवति नाम तदेव अत्र जनेरुसिः इति उसिः इति अनुवर्तते मुहधातोः व्याख्याता कथयन्नेव अस्ति सूत्रार्थं मुह वैचित्ये अस्मात् उसिः स च किदित्यर्थः कित्वान्न गुणः तर्हि मुह उस् मुहुस् अन्यथा लघुपदगुणः भवति स्म मोहुस् इति भवति स्म व्याख्याता कथयति मुहुः पुनः पुनः शश्वत् इत्यमरः मूले उक्तं खलु मुहुरव्ययम् अव्ययत्वात् एकमेव रूपम् अत्र भवति इति भावः सम्यक् अग्रे सूत्रमस्ति मूले बहुलमन्यत्रापि कोऽर्थः नाम उसि प्रत्ययस्य प्रसङ्गः वर्तते खलु नाम यधातवः तावता उक्ताः तेभ्यः अन्ये केचन धातवः तेभ्यः अपि उसि प्रत्ययः भवति बहुलं नाम लक्ष्यानुरोधेन तत्र उदाहर्यते आचक्षुः परिचक्षुः इति आङ्पूर्वकात् चक्षिङ् धातोः उसि प्रत्यय आचक्षुः एवं परि उपसर्गपूर्वकात् उसि प्रत्यय परिचक्षुः
एवं खलु। वस्तुतः गतसूत्रेणैव इदं सिद्ध्यति, परन्तु प्रपञ्चार्थमिदम् उक्तं। कदाचित् अन्योपि धातुः यदि तथा दृश्यते शिष्टाप्रयोगानुसारं तर्हि तत्रापि अयम् उसिः कर्तुं शक्यः भवतु। अग्रे सूत्रं भवति, तत्र व्याख्याता इङ्गितं करोति कृ इति एवम् इङ्गितं करोति। मूले पश्यामः सूत्रं कृ श्वरच् श्वरच् इति प्रत्ययो भवति। कृ इति पञ्चम्यन्तं भवति, श्वरच् इति प्रथमान्तं भवति। व्याख्याता सूत्रार्थं कथयति कृविक्षेपे गृनिगरणे श्रुहिंसायां वृञवर्णे चते याचने एभ्यः श्वरच् स्यादित्यर्थः। श्वरचः तत्र वर इति अवशिष्येत किल, लक्ष्यं भवति। कर्वरः व्याघ्ररक्षसोः, व्याख्याता कथयति षित्वं ङीषर्थं। सम्यक्। तर्हि कृधातोः श्वरच् अस्य वर अवशिष्यते। कृवर धातोः गुणः। कर्वर कोऽर्थः? व्याघ्रः अथवा रक्षः अर्थात् राक्षसः। एवमेव गृनिगरणे धातोः गृ श्वरच् गृवर गुणः गर्वरः कोऽर्थः? अहङ्कारी। स्त्रीलिङ्गे तर्हि षित्वात् तत्र गर्वरी इति स्यात्। कर्वरी इत्येतस्य कर्वरी इति स्यात्। अग्रे श्रुहिंसायाम् इति धातोः श्वरचि शर्वर ङीषि शर्वरी रात्रिः। ततः वृञ धातोः श्वरचि वर्वरः इति रूपं दत्तमस्ति मूले। वर्वरः प्राकृतो जनः इति कथ्यते। सामान्यः जनः इति भावः। ततः अग्रे धातुः भवति सूत्रे चत्, चते याचने एदितधातुः खलु। अतः चत्वर अङ्गणविशेषः चत्वरम् इति साधितमस्ति मूले। इति अयं विशेषः अस्मिन् सूत्रे भवति। अग्रिमं सूत्रं पश्यामः। नौ सदेः अन्तिमं सूत्रमिदं भवति। नौ इति सप्तम्यन्तं, सदेः इति पञ्चम्यन्तं भवति। सम्यक्। कृ इत्यादि सूत्रात् श्वर्च् इति अनुवर्तते। तत्र व्याख्याता कथयति नावुपपदे शद्लुविशरणगत्यवसादनेष्वित्यस्मात् श्वरच् स्यादित्यर्थः। षित्वफलं दर्शयन्नुदाहरति निषद्वरी रात्रिरिति। आदौ ततः पूर्वमूले अन्यदपि उदाहरणं दत्तं खलु। निषद्वरस्तु जम्बालः इति उच्यते, पङ्कविशेषः। तर्हि नि अस्मात् परतः अयं सद् इति धातुः, सद् धातुः खलु। व्याख्यात्रा किमुक्तं? षद्लु सम्यगेव, सम्यक् क्षोपदेशः। नि सद् इति भवति। ततः प्रकृते सदिरप्रत्ययः इत्यनेन षत्वं भवति। निषद् श्वरच् परतः अस्ति एव। निषद्वर विभक्तिकार्ये कृते निषद्वरः इति सिद्ध्यति। ततः स्त्रियां तु षित्वात् ङीषि सति निषद्वरी इति च सिद्ध्यति। निषद्वरी रात्रिः।
अग्रे व्याख्याता कथयति इत्युणादिषु द्वितीयः पादः मूले चोक्तम् इत्युणादिषु द्वितीयः पादः सम्यक् एवञ्च अयं पादः सम्पन्नः अपि च उणादिषु द्वितीयस्य पादस्य अस्माकं क्रमे अष्टमश्च एषः पाठः सम्पन्नतां गतः अग्रिमपाठे वयम् उणादिषु तृतीयस्य पादस्य प्रथमं पाठम् आरप्स्यामहे मङ्गलं श्रौत्रार्हन्ति जनिर्गुणैर्महर्षिभिरहर्तिकं तोष्टुयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।